अष्टलक्ष्मी अष्टोत्तर। ओं श्री लक्ष्म्यै नमः। ओं श्री महालक्ष्म्यै नमः। ओं धनलक्ष्म्यै नमः। ओं श्री धान्यलक्ष्म्यै नमः। ओं श्री ऐश्वर्यलक्ष्म्यै नमः। ओं श्री भोगलक्ष्म्यै नमः। ओं श्री त्यागलक्ष्म्यै नमः। ओं श्री सन्तानलक्ष्म्यै नमः। ओं श्री इच्छालक्ष्म्यै नमः। ओं श्री इष्टार्थलक्ष्म्यै नमः। ओं श्री क्रियालक्ष्म्यै नमः। ओं श्री साधनचतुष्टय सम्पन्नलक्ष्म्यै नमः। ओं श्री जललक्ष्म्यै नमः। ओं श्री वैराग्यलक्ष्म्यै नमः। ओं श्री ज्ञानलक्ष्म्यै नमः। ओं श्री धैर्यलक्ष्म्यै नमः। ओं श्री सुरलक्ष्म्यै नमः। ओं श्री शुद्धलक्ष्म्यै नमः। ओं श्री सत्यलक्ष्म्यै नमः। ओं श्री आनन्दलक्ष्म्यै नमः। ओं श्री योगलक्ष्म्यै नमः। ओं श्री नित्यलक्ष्म्यै नमः। ओं श्री शुद्धैश्वर्यलक्ष्म्यै नमः। ओं श्री सदालक्ष्म्यै नमः। ओं श्री निश्चललक्ष्म्यै नमः। ओं श्री निर्गुणलक्ष्म्यै नमः। ओं श्री मोक्षलक्ष्म्यै नमः। ओं श्री क्षीरसागरपुत्रे नमः। ओं श्री काममोक्षाय नमः। ओं श्री क्षीरस्वरूपाय नमः। ओं श्री शक्त्यादिशक्त्यै नमः। ओं श्री सर्वशक्त्यै देवीशक्त्यै नमः। ओं श्री रेणुकायै नमः। ओं श्री सीतायै नमः। ओं श्री द्रौपद्यै नमः। ओं श्री भारत्यै नमः। ओं श्री कोल्लापुरवासिने नमः। ओं श्री चतुर्विधफलपुरुषार्थप्रदायै नमः। ओं श्री अन्तर्ज्योत्यै नमः। ओं श्री शाश्वतायै नमः। ओं श्री जगन्मात्रे नमः। ओं श्री जगज्जनन्यै नमः। ओं श्री प्रेमस्वरूपायै नमः। ओं श्री आनन्दमालायै नमः। ओं श्री सोऽहं भावायै नमः। ओं श्री सिद्धिबुद्धिप्रदायिन्यै नमः। ओं श्री चित्तानन्दप्रसन्नायै नमः। ओं श्री मुक्तिमार्गदायै नमः। ओं श्री जीवन्मुक्त्यै नमः। ओं श्री इडापिङ्गळ सुषुम्नामार्गायै नमः। ओं श्री हिरण्यगर्भधारिण्यै नमः। ओं श्री आदित्यानन्दायै नमः। ओं श्री अज्ञानतिमिरनाशिन्यै नमः। ओं श्री नित्यानन्दप्रकाशिन्यै नमः। ओं श्री सर्वात्मकारिण्यै नमः। ओं श्री कोटिसूर्यप्रकाशिन्यै नमः। ओं श्री हंसवाहनायै नमः। ओं श्री ब्रह्मविष्णुशिवात्मिकायै नमः। ओं श्री त्रिगुणातीतायै नमः। ओं श्री सगुणनिर्गुणनिवासिन्यै नमः। ओं श्री दुर्गी चामुण्डेश्वर्यै नमः। ओं श्री महाकाळीस्वरूपिण्यै नमः। ओं श्री ज्ञानपूर्णसम्पन्नायै नमः। ओं श्री श्रीमन्महादेवी गाम्भीरायै नमः। ओं श्री सर्वमङ्गलायै नमः। ओं श्री तेजोरूपतेजायै नमः। ओं श्री हरिप्रियस्वरूपायै नमः। ओं श्री वैकुण्ठनिवासिन्यै नमः। ओं श्री भक्तज्ञानवैराग्यदायिन्यै नमः। ओं श्री दुष्टशिक्षणशिष्टपरिपालनायै नमः। ओं श्री परमपावनायै नमः। ओं श्री शुद्धब्रह्मस्वरूपिण्यै नमः। ओं श्री इहलोकपरलोकसाधिन्यै नमः। ओं श्री मूलप्रकृतिस्वरूपिण्यै नमः। ओं श्री साधुसज्जनपरिपालिकायै नमः। ओं श्री शरणागतरक्षिण्यै नमः। ओं श्री सनातन्यै नमः। ओं श्री हरिवक्षस्थलनिवासिन्यै नमः। ओं श्री अभयहस्तायै नमः। ओं श्री हस्तामस्तकसंयोगायै नमः। ओं श्री शोकमोहविनाशिन्यै नमः। ओं श्री हृदयकमलनिवासिन्यै नमः। ओं श्री लीलामानुषरूपिण्यै नमः। ओं श्री महामायास्वरूपिण्यै नमः। ओं श्री मोक्षसाम्राज्ञै नमः। ओं श्री कामधेनु कृक्षायै नमः। ओं श्री इष्टानिष्ट। फलरहितायै नमः। ॐ श्री श्रद्धाभक्तिप्रदायिन्यै नमः। ॐ श्री दीनजनबन्धवे नमः। ॐ श्री चञ्चलायै नमः। ॐ श्री अस्थिरायै नमः। ॐ श्री स्थिरायै नमः। ॐ श्री करुणाकर्ये नमः। ॐ श्री नित्यकल्याणस्वरूपिण्यै नमः। ॐ श्री कमलाकलानिवारिण्यै नमः। ॐ श्री नित्यानित्यविवेचिन्यै नमः। ॐ श्री अणुरेणुतृणकाष्ठस्वरूपिण्यै नमः। ॐ श्री महाभयनिवारिण्यै नमः। ॐ श्री विशालबुद्धिनिवासिन्यै नमः। ॐ श्री ब्रह्मविद्यस्वरूपिण्यै नमः। ॐ श्री तपोलोकायै नमः। ॐ श्री तपःसिद्ध्यै नमः। ॐ श्री त्रिकालज्ञानस्वरूपिण्यै नमः। ॐ श्री सदापूर्णेश्वर्यै नमः। ॐ श्री साररूपायै नमः। ॐ श्री सालोक्यायै नमः। ॐ श्री शाश्वतायै नमः। ॐ श्री विदेहमुक्तिकैवल्यायै नमः। इति श्री अष्टलक्ष्मी अष्टोत्तर सम्पूर्णम्।